जीव अष्टकम एक ऐसा स्तोत्र है जो आत्मा जीव और भगवान श्री कृष्ण के बीच के शाश्वत और प्रेमपूर्ण संबंध को समझने में मदद करता है ये हमें सिखाता है कि हमारी आत्मा का असली स्वभाव भौतिक संसार की सीमाओं से परे है और हमारी अंतिम पूर्ति भगवान कृष्ण की सेवा में है अहं सत्यो सत्यांश सत्यस्वरूप अहम् अखिलेद्यश अदाह्य अशोष अहं कृष्णदास अहं कृष्णदास नाहं ब्रह्मा विष्णु बसो नाहम् आदित्यो मरुत यक्षदेव नाहं बालवृद्धश्च नारी पुरुष अहं कृष्णदास अहं कृष्णदास अहम् अजन्मा अव्ययो मुक्तसत्य अहं पुरुषो नित्यर अहं कृष्णांश कृष्ण क्रिश्न देवस्य अंश अहं कृष्णदास अहं कृष्णदास नाहं मे तत्तेहश्च ना तस्य अङ्ग नाहं कस्य सङ्गश्च नाहम् असङ्ग नाहं पञ्च प्राण नाहं पञ्चकोश अहं कृष्णदास अहं कृष्णदास अहं गुणातीत अहं काला आनंदो स्वरूपो हम आनन्दो शिव स्वरूपोऽ सत्यः अहं हम कृष्णस्य दास अहं कृष्णदास अहं कृष्णदास सह एकत्वम् सम्बन्धम् अहं तेन सह सम्बन्धं पृथकम् अहं तद् अचिन्त्यम् अहं कृष्णदास अहं कृष्णदास मम रूपो शुद्ध अहम अनले देहे आबद्ध अहम अहं शत आशया निब अहं कृष्णदास अहम कृष्णदास अहं कृष्णदास कृष्णदास अहं कृष्णदास अहं कृष्णदास अहं कृष्णदास